श्रीयन्त्रोद्धारक हनुमतिस्तोत्रं नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभ्रम पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकां नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशत्नकोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षटेकोणमण्डलमध्यगां चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं हंसमन्त्रिप्रवक्तारं सर्वजीवनीयामकां प्रभञ्जनशब्दवाच्येन सर्वदुमर्तभञ्जकां सर्वदाभीष्टदातारं सत्तावैदृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षणादिप्राणहन्तारं लङ्कादहन्ततत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सिद्धि सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः तिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभ्रम पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकां नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशत्नकोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षटेकोणमण्डलमध्यगां चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं हंसमन्त्रिप्रवक्तारं सर्वजीवनीयामकां प्रभञ्जनशब्दवाच्येन सर्वदुमर्तभञ्जकां सर्वदाभीष्टदातारं सत्तावैदृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षणादिप्राणहन्तारं लङ्कादहन्ततत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सिद्धि सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः तिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां
धनार्थी लभते धनं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभ्रम पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकां नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशत्नकोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षटेकोणमण्डलमध्यगां चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं हंसमन्त्रिप्रवक्तारं सर्वजीवनीयामकां प्रभञ्जनशब्दवाच्येन सर्वदुमर्तभञ्जकां सर्वदाभीष्टदातारं सत्तावैदृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षणादिप्राणहन्तारं लङ्कादहन्ततत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सिद्धि सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभ्रम पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकां नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशत्नकोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षटेकोणमण्डलमध्यगां चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं हंसमन्त्रिप्रवक्तारं सर्वजीवनीयामकां प्रभञ्जनशब्दवाच्येन सर्वदुमर्तभञ्जकां सर्वदाभीष्टदातारं सत्तावैदृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षणादिप्राणहन्तारं लङ्कादहन्ततत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सिद्धि सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां
धनार्थी लभते धनं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभ्रम पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकां नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशत्नकोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षटेकोणमण्डलमध्यगां चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं हंसमन्त्रिप्रवक्तारं सर्वजीवनीयामकां प्रभञ्जनशब्दवाच्येन सर्वदुमर्तभञ्जकां सर्वदाभीष्टदातारं सत्तावैदृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षणादिप्राणहन्तारं लङ्कादहन्ततत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सिद्धि सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः तिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभ्रम पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकां नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशत्नकोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षटेकोणमण्डलमध्यगां चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं हंसमन्त्रिप्रवक्तारं सर्वजीवनीयामकां प्रभञ्जनशब्दवाच्येन सर्वदुमर्तभञ्जकां सर्वदाभीष्टदातारं सत्तावैदृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षणादिप्राणहन्तारं लङ्कादहन्ततत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सिद्धि सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः तिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां
धनार्थी लभते धनं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभ्रम पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकां नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशत्नकोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षटेकोणमण्डलमध्यगां चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जिलां हंसमन्त्रिप्रवक्तारं सर्वजीवनीयामकां प्रभञ्जनशब्दवाच्येन सर्वदुमर्तभञ्जकां सर्वदाभीष्टदातारं सत्तावैदृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षणादिप्राणहन्तारं लङ्कादहन्ततत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सिद्धि सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभ्रम पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकां नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशत्नकोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षटेकोणमण्डलमध्यगां चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जिलां हंसमन्त्रिप्रवक्तारं सर्वजीवनीयामकां प्रभञ्जनशब्दवाच्येन सर्वदुमर्तभञ्जकां सर्वदाभीष्टदातारं सत्तावैदृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षणादिप्राणहन्तारं लङ्कादहन्ततत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सिद्धि सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां
धनार्थी लभते धनं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभ्रम। पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं। रामप्रियतं देवं भक्ताभीष्टप्रदायिकां। नानारत्नसमायुक्तं कुण्डलादिविराजितं। द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं। त्रिशत्कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं। पद्मासनस्थितं देवं षटेकोणमण्डलमध्यगां। चतुर्भुजं महाकायं सर्ववैष्णवशेखरं। गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं। हंसमन्त्रिप्रवक्तारं सर्वजीवनीयामकां। प्रभञ्जनशब्दवाच्येन सर्वदुमर्तभञ्जकां। सर्वदाभीष्टदातारं सत्तावैदृढमाहवे। अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं। कपीनां प्राणदातारं सीतान्वेषणतत्परम्। अक्षणादिप्राणहन्तारं लङ्कादहन्ततत्परं। लक्ष्मणप्राणदातारं सर्ववानरयूथपं। किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतेः सिद्धि सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः। वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभ्रम। पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं। रामप्रियतं देवं भक्ताभीष्टप्रदायिकां। नानारत्नसमायुक्तं कुण्डलादिविराजितं। द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं। त्रिशत्कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं। पद्मासनस्थितं देवं षटेकोणमण्डलमध्यगां। चतुर्भुजं महाकायं सर्ववैष्णवशेखरं। गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं। हंसमन्त्रिप्रवक्तारं सर्वजीवनीयामकां। प्रभञ्जनशब्दवाच्येन सर्वदुमर्तभञ्जकां। सर्वदाभीष्टदातारं सत्तावैदृढमाहवे। अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं। कपीनां प्राणदातारं सीतान्वेषणतत्परम्। अक्षणादिप्राणहन्तारं लङ्कादहन्ततत्परं। लक्ष्मणप्राणदातारं सर्ववानरयूथपं। किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतेः सिद्धि सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः। वाञ्छितं लभतेऽभीष्टं शण्यमासाभयन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां
धनार्थी लभते धनं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभ्रम पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतं देवं भक्ताभीष्टप्रदायिकां नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्षणोपेतं श्रवणपीठविराजितं त्रिशत्नकोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षटेकोणमण्डलमध्यगां चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हदिस्थितो सुकृताञ्जलिं हंसमन्त्रिप्रवक्तारं सर्वजीवनीयामकां प्रभञ्जनशब्दवाच्येन सर्वदुमर्तभञ्जकां सर्वदाभीष्टदातारं सत्तावैदृढमाहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षणादिप्राणहन्तारं लङ्कादहन्ततत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतेः सिद्धि सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यः पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेभीष्टं शण्यमासाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। श्रीहनुमतिस्तोत्रं सम्पूर्णम्।